आयितु त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्भक्तारमवदो अवदो अवदुभक्ताम् ॐ शान्ति शान्ति शान्तिः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशेषाध्याय शरणौ यशः शरणं धम्मवच्चदम् अदानसकुण्डिलाय उपनिषदं व्याख्यास्यामः पञ्चस्परिकरणेषु अधियोगमधिजौदिजमधिजमधिरजमध्यात्मम्
यदाहं परिमृजयत्वा यदा भप्रवदायन्ते यदा मात्वाजर्जरम् एवमहाब्रह्मचारिणः बालरायन्त सर्वरत्वात् प्रणेयो विप्रमावादिप्रमावध्यस्स भूर्भुवस्सुवरिवायेताभ्यस्रोऽव्याकृतयः तासानु तस्मै ताञ्जवृत्ते वामनस्य प्रवेदयते मयि तद्ब्रह्मा स आत्मा अङ्गान्यन्यदेवताः भूरिदिवायं लोकः भुवयित्यन्तरिक्षं सुवयित्यदौ लोकः मलयित्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिदिवा अग्निः भुवयिवायुः सुवयित्यादित्यः मलयि चन्द्रमाः चन्द्रमसा वाव सर्वाणि यो देवं विगृह्यन्ते भूरिदिवा रुद्रः भुवयि सामानि सुवयि ऋतुभूमि मलयि ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिदिवैकानः भुवयित्यवानः सुवयिर्यानः मलयित्यन्नो अन्येन वादस्मे प्राणामभियन्ते भावायेनातदनुसस्तगुस्ता सदस्सदस्रोऽध्याहृदयः तायो वेद तमेन ब्रह्मा सर्वे त्वयि देवा परिमावहन्ति स्वय एकोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण वायुके ययेतनैवावलम्बते तेन्द्रयोनिः यत्रासौ वेदान्तो विवर्तते यमोऽयतीर्घकाले भूरिजगन्मृतिर्दयति भुवयि वायो सुवयित्यादित्ये मलयि ब्रह्मणि वाक्परिषद्यस्पतिः श्रोत्रवदिर्विज्ञानबलिः येन ततो बाले आसादशरीरं ब्रह्मा सत्यात्मा प्राणानां परमानन्दं स्वान्तिदमृतमृतम् इति प्राचीनो योगवास प्रियं ज्योतिरो अग्निर्वायुरादित्यश्चन्द्रमानक्षत्राणि आपवोषधयो वनस्पतयः आत्मा इत्यधिभूतान् अदाध्यात्मा प्राणो यानो वानपुदानसमानः तच्छस्त्रोत्रं मनोवाक् त्वत्कर्मवागं सङ्गस्सावासिमज्ञाम् एतदनिविदाय रुविनमोद वान्तं वा इदगं सर्वम् आज्ञेनैव वाक्लग्विप्रणोतीति ओमिति ब्रह्मा ओमिति सर्वम्
च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतीतयश्च स्वाध्याय प्रवचने च मानसं च स्वाध्याय प्रवचने च प्रजाय स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजाश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवदामि तव इति तवो नित्यमौलिः स्वाध्याय प्रवचने ये वेदिनादो मौकल्यः तद्दिदवः अलं मृगशरेया केते वृत्तं गिरेदिव ऊर्ध्वमिन्द्रो वाजिनीवत्ममुदन्मे त्रिणकं सवज्जनं तुमेदामृतोदिरा गिरित्रिगङ्गो वेदानवचनं वेदमनुष्याचार्यो देवादिनमन्वास्ते सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमद आचार्याय प्रियं धर्मावृत्य प्रजानन्दं मायवच्चेति सत्यानामनिधव्यं धर्माणामनिधव्यं कुशलान्नप्रमनिधव्यं भूत्रैनप्रमनिधव्यं स्वाध्याय प्रवचनाभ्यान्नप्रमनिधव्यं देवविद्यायाभ्यान्नप्रमनिधव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यानि गणवद्यानि कर्माणि यानि सेवितव्यानि दोरितराणि यान्यस्माकं सुसरितानि तानि द्वयोमास्यानि दोरितराणि एकेकात्मस्यैकान्तो ब्राह्मणः एकाग्रयागणे तत्सरितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयं श्रिया ध्येयं प्रिया ध्येयं प्रिया ध्येयं संविदा ध्येयम् अदयदिदे कर्मविधिकर्ता वा वृत्तविधिकर्ता वा स्यात् ब्राह्मणाः संवर्षिणः युक्ताः अलूषा धर्मजामास्यो यदारे दत्तभक्तेरन् धर्मभक्तेवा अवाप्यादेशो ये दत्त ब्राह्मणाः संवर्षिणः युक्ताः अलूषा धर्मजामास्यो यदारे देषु मध्येरन्
यदा वसन्तो अस्यादीदायम् शरद्धविः सप्ताद्यारन् परिदयः कृता देवायज्ञं तन्वानाः पुरुषं भज तैयज्ञं परिनिर्वोक्षन् पुरुषं ध्यानमग्रः तेन देवायजन्त सात्यारुषयज्जये तस्माद्यज्ञा सर्वभूतः सम्प्रदं वृषराज्यं वसोदप्तानचक्रे वायुपुजाने आरण्यां राम्यां जये तस्माद्यज्ञा सर्वभूतः वृषश्रावाणि जग्निरे छन्दागुं निजग्निरे तस्माद् यदुद्धस्मान् जायत तस्मादस्मा जायन्त ये केतो मयादरः भावो गरग्निरे तस्मात् जाता अजावयः यत्पुरुषं जडलुः कडिलाव्यकल्पयन् मुखं विमस्य